योगेन्द्राय तदानाथ भगवत्पावनाय च तच्छनुस्त्वं विमले विशोकामाददादति स्वाहा। नमस्तस्मै भागवते वासुदेवाय साक्षिणे या इदं कृपया कसमे व्याचक्षेतमोच्यते स्वाहा। योगेन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसार सर्वदष्टव्यो विष्णुरामानमुच्यता स्वाहा। भवभावे यथा भक्ते पादयोस्तव जायते यथा कुरु स्वातद्देवा न तं नो यतद्भव स्वाहा। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनास्तां तं नमामि हरिं परं स्वाहा। तदेयं अस्तु गोविन्द तुभ्यमेव समर्पये तेन त्वाङ्घ्रिकमले रतिं मे यच्छ शाश्वतीं स्वाहा। ओम भूर्भुवः श्री भागवत महापुराण पुरुषोत्तमाय स्वाहा। ओम श्री बालकृष्णचंद्राय स्वाहा। ओम श्री राधा वल्लभाय स्वाहा। ओम श्री जानकी वल्लभाय स्वाहा। ओम सच्चिदानंदाय स्वाहा। ओम नमो भगवते वासुदेवाय स्वाहा। ओम श्री नमो भगवते वासुदेवाय स्वाहा। ओम आदौ देवकी देव गर्भजननं गोपीगृहे वर्धनं माया पूतन जीवतापहरणं गोवर्धनोद्धारणं कंसाच्छेदन कौरवादिहननं कुन्ते सुतापालनं एतद् भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। ओम श्री भागवत महापुराण पुरुषोत्तमाय स्वाहा। कृष्णाय वासुदेवाय।